श्रीगुरुभ्यो नमः। वाक्यान्वयात् बृहदारण्यके मैत्रेयी ब्राह्मणे अधीयते न वा अरे पत्युः कामाय इत्युपक्रम्य न वा अरे सर्वस्य कामाय सर्वं प्रियं भवत्यात्मनस्तु कामाय सर्वं प्रियं भवति आत्मा वा अरे द्रष्टव्य श्रोतव्यो मंतव्यो निदिध्यासितव्यो मैत्रेयी आत्मनो वा अरे दर्शनेन श्रवणेन मत्या विज्ञानेन इदं सर्वं विदितम् इति। इदं विषयवाक्यं तत्र एतद् विचिकित्स्यते सन्दिह्यते किं विज्ञानात्मैव अयं द्रष्टव्य श्रोतव्यत्वादिरूपेण उपदिश्यते आहोस्वित् परमात्मा इति। संसारी आत्मा उपदिश्यते वा असंसारी आत्मा उपदिश्यते वा इति संशयः। विषयवाक्यस्य सन्दर्भस्तु पूर्वमेव उक्तः। तर्हि संशयः कुतः इति ज्ञातुं शक्यते अस्माभिः। कुतः पुनरेषा विचिकित्सा प्रियसंसूचितेन आत्मना भोक्त्रा उपक्रमात् विज्ञानात्मोपदेशः इति प्रतिभाति तथा आत्मविज्ञानेन सर्वविज्ञानोपदेशात् परमात्मोपदेशः इति। पश्यन्तु, प्रियसंसूचितेन आत्मना भोक्त्रा प्रियसंबंधी आत्मा, प्रियः आत्मा, प्रीत्यास्पदः आत्मा इति खलु प्रतीयते आरम्भे पतिपत्न्यादि संबंधित्वेन उपदेशात्। न वा अरे पत्युः कामाय पतिः प्रियो भवति आत्मनस्तु इत्युक्ते स्वस्य इत्यर्थः प्रतीयते। न वा अरे पत्युः प्रयोजनाय पतिः प्रियो भवति कस्य पत्न्याः इति तत्र वाक्यार्थो लभ्यते। तर्हि न वा अरे पत्युः कामाय पत्युः प्रयोजनाय पतिः प्रियो भवति आत्मनस्तु कामाय स्वस्य कामाय, स्वस्य इत्युक्ते पत्न्याः इति स्वयमेव तत्र अर्थो लभ्यते प्रतिसम्बन्धित्वेन। एवञ्च पतिपत्न्यादिभावस्तु भोक्तुरेव आत्मनः युज्यते न तु असंसार्य आत्मतत्त्वस्य। परमप्रेम आस्पदत्वञ्च तस्य न घटते किन्तु अहमर्थस्यैव। एवञ्च अहमर्थः यः भोक्ता, अहमिति प्रतीयमानः यः भोक्ता आत्मा, भोक्त्रात्मा, स एव अत्र उपक्रमे प्रतीयते। इदमेव उक्तं प्रियसंसूचितेन आत्मना भोक्त्रा उपक्रमात् विज्ञानात्मोपदेश इति प्रतिभाति। परमात्मपक्षोऽपि प्रतिभाति। कथम् इत्युक्ते आत्मविज्ञानेन सर्वविज्ञानोपदेशात्। आत्मनो वा अरे दर्शनेन श्रवणेन मत्या विज्ञानेन इदं सर्वं विदितम् इत्युपसंहारः। तर्हि उपसंहारे एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा श्रूयते। इदञ्च परमात्मपक्षे सङ्गच्छते इति कृत्वा कोटिद्वय परस्परविरुद्धकोटिद्वय उत्थानात् संशयः। किं तावत् प्राप्तं विज्ञानात्मोपदेश इति। कस्मात्? उपक्रमसामर्थ्यात्। उपक्रमानुसारेण निर्णयः कर्तव्यः इति। असञ्जातविरोधित्वन्यायेन पतिजाया पुत्र वित्तादिकं हि भोग्यभूतं सर्वं जगत् आत्मार्थतया प्रियं भवति इति प्रियसंसूचितं भोक्तारम्। इदमेव प्रियसंसूचितम् इत्यस्य अर्थः वर्ण्यते। न वा अरे पत्युः कामाय, न वा अरे जायायाः कामाय, न वा अरे पुत्रस्य कामाय इत्येवं पर्यायेषु प्रियजाया पुत्रवित्तादिकं हि भोग्यभूतं सर्वं जगत् उपस्थापितमस्ति। इदञ्च इदं सर्वम् अस्माकं प्रियं भवति। कुतः प्रियं भवति? स्वस्य उपयुज्यमानत्वात् इति खलु हेतुः उक्तः। स्वस्य कृते उपयुज्यमानत्वात्। तत्र स्वपदार्थकः भोक्ता एव इति। आत्मार्थतया प्रियं भवति इति प्रियसंसूचितं भोक्तारम् आत्मानम् उपक्रम्य अनन्तरम् इदम् आत्मनः दर्शनाद्युपदिश्यमानम्। अनन्तरं नाम अन्ते आत्मनः दर्शनम् उपदिश्यते। द्रष्टव्यश्रोतव्यः इत्यादिना दर्शनादिकम् उपदिश्यमानं कस्य अन्यस्य आत्मनः स्यात्। अन्यस्य कस्यचित् दर्शनीयत्वम् उच्यते इत्युक्ते उपक्रमेण सह विरोधो भवति। न केवलम् उपक्रमेण विरोधः, मध्येपि इदं महद्भूतम् अनन्तम् अपारं
विज्ञानघन एव एतेभ्यो भूतेभ्यः समुत्थाय तान्येव अनुविनश्यति न प्रयत्य संज्ञास्ति इति प्रकृतस्यैव महतो भूतस्य द्रष्टव्यस्य भूतेभ्यः समुत्थानं विज्ञानात्मभावेन ब्रुवन् विज्ञानात्मन एव इदं द्रष्टव्यत्वं दर्शयति। इदमप्यस्ति पश्यन्तु वाक्यम्। इदं महद्भूतम् अनन्तम् अपारं विज्ञानघनः एव। विज्ञानघनः इति शब्दप्रयुक्तः। सः एतेभ्यो भूतेभ्यः समुत्थाय तान्येव अनुविनश्यति। मरणकाले प्रायणकाले एतेभ्यो भूतेभ्यः समुत्थाय तान्येव अनुविनश्यति। तेषां भूतानां विनाशम् अनु अयमपि विनश्यति इति प्रस्तावो वर्तते। तस्य यथाश्रुतार्थं पश्यामश्चेत् तावानेव। न प्रयत्य संज्ञा अस्ति। शरीरनाशात् परं तस्य संज्ञा विज्ञानं नास्ति। तावत्पर्यन्तमेव विज्ञानं। नैयायिकाः वदन्ति खलु शरीरावच्छिन्ने आत्मन्येव ज्ञानं जायते इतिवत् न प्रयत्य संज्ञा अस्ति। शरीरावच्छेदः यदा नष्टः ततः परं संज्ञा एव नास्ति इत्युक्ते विज्ञानं नास्ति इत्यर्थः। इत्येवम् एका श्रुतिरस्ति मध्ये। इति तर्हि प्रकृतस्यैव महतो भूतस्य द्रष्टव्यस्य भूतेभ्यः समुत्थानं विज्ञानात्मभावेन ब्रुवन्। विज्ञानात्मा खलु तत्र उच्यते। तस्य खलु विज्ञानोत्पत्तिः शरीरात् निष्क्रमणम् इत्येतत् सर्वं विज्ञानात्मनो जीवस्यैव घटते इति विज्ञानात्मन एव इदं द्रष्टव्यत्वं दर्शयति। तथा विज्ञातारमरेकेन विजानीयात् इति कर्तृवचनेन शब्देन। पश्यन्तु, विज्ञातारम् इति कर्तृवचनं विज्ञानकर्ता विज्ञानाश्रयः इत्यर्थः। विज्ञातारं केन विजानीयात्? अन्यत् सर्वं विज्ञाता विजानाति। अन्यत् सर्वं एतेभ्यः भूतेभ्यः समुत्थाय नाम अत्र महद्भूतं समुत्तिष्ठति भूतेभ्यः समुत्तिष्ठति इति खलु। आम् आम् आम्। महद्भूतशब्देन आत्मा उच्यते। विज्ञानघनः नाम उपहितम् अन्तःकरणावच्छिन्नचैतन्यम् इति। इदानीं तथा स्वीकर्तव्यं। पश्चात् ईषत् परिवर्तनीयं भवेत्। एतेभ्यः भूतेभ्यः इति बहुवचनान्तशब्देन विषयाः वा? भूतानि पञ्चभूतानि। पञ्चभूतानि। अत्र रत्नप्रभां पश्यामि किमस्ति इति पश्यामि। इदं महद्भूतं तस्य व्याख्यानं कुर्वन्ति। इदम् इत्यस्य प्रत्यक् इत्यर्थः। महत् अपरिच्छिन्नं, भूतं सत्यम् अनन्तं नित्यम् अपारं सर्वगतं चिदेकरसम् इति अर्थः। एतेभ्यः कार्यकरणात्मना जायमानेभ्यः भूतेभ्यः पञ्चभूतेभ्यः इत्येव अर्थः। पञ्चभूतानां खलु एते शरीर आदि संघातादयः परिणामाः भवन्ति। अतः ये कार्यकरणात्मना जायमानेभ्यो भूतेभ्यः सामान्येन उत्थाय भूतोपाधिकं जन्म अनुभूय तान्येव भूतानि लीयमानानि अनुसृत्य विनश्यति। कथं विनश्यति इत्युक्ते औपाधिकमरणानन्तरं विशेषधीर्नास्ति इति श्रुत्यर्थः। औपाधिकं मरणम्। अत्र एतदनन्तरं स्वयमेव सः प्रतिपादयति। विनश्यति इत्यनेन मूलोच्छेदः मया नोच्यते, औपाधिक एव अत्र नाशो विवक्षितः इति स्वयमेव याज्ञवल्क्यः स्पष्टीकरोति। न वा अरे अहं नाशं ब्रवीमि इत्यादिना अविनाशी वा अरे अयमात्मा इत्यपि अत्रैव अस्ति। न वा अरे अहं मोहं ब्रवीमि, नाशं ब्रवीमि इति न। अहं मोहं न तत्र भ्रान्त्या किञ्चित् उक्तमिति न। अयम् आत्मा अविनाशी एव इत्यपि अग्रे वदति। एवञ्च आत्मनः अविनाशित्वं वदन्नेव औपाधिकं नाशं प्रतिपादयति। औपाधिकोऽपि नाशः कस्य सङ्गच्छते इत्युक्ते जीवात्मनः एव सङ्गच्छते, न तु परमात्मनः इति कृत्वा नाम शरीर नाशम् अनु नाशः इत्यादि प्रतिपाद्यमानं जीवात्मानमेव उपस्थापयति इति स्पष्टं प्रतीयते। एवं तदेव। तथा
विज्ञातारमरे केन विजानीयात् इति कर्तृवचनेन शब्देन उपसंहरन् विज्ञानात्मानमेव इह उपदिष्टं दर्शयति। विज्ञातारम् अरे केन विजानीयात् अन्यत् सर्वं जगति विद्यमानं यः विजानाति विज्ञाता यः पदार्थः तं केन उपकरणेन वयं ज्ञातुं शक्नुयाम इति तं केन विजानीयात् इत्युक्ते सः ज्ञानस्य विषयो न इत्येवं प्रतिपादनं वर्तते। आत्मा ज्ञानविषयो न इति सर्वत्र उपनिषत्सु नाम ज्ञानविषयो न इत्यस्य अर्थः कः तत्र प्रमाणेन ज्ञातव्यो न इति वृत्तिविषयो न इत्यर्थो न आत्मा प्रमाणेन ज्ञातव्यो न इति अभिप्रायेण अनेकाः श्रुतयः सन्ति। इदमपि अत्र जीवात्मैव विवक्षितः इत्यत्र लिङ्गं यतोहि परमात्मा प्रमाणेन ज्ञातव्य एव प्रमाणेनैव ज्ञातव्यः। ये विज्ञाता इति वयमेव विज्ञातारः वयमेव गृहीताः न तु परमात्मा। अहम् इति अहमर्थः खलु असन्दिग्धः अविपर्यस्तः लोके प्रसिद्धः। अहमस्मि वा न वा इति सन्देहो नास्ति कस्यापि। अहं नास्मि इति विपर्ययो नास्ति इत्यादिकम् उच्यमानं जीवात्मविषये खलु। परमात्मा अस्ति न वा इति महान् सन्देहो वर्तते। एवञ्च सन्देहाद्यगोचरत्वं प्रमाणजन्यज्ञान अविषयत्वम् इत्युक्ते मम सत्ता अहमत्र अस्मि इत्यत्र प्रमाणेन ज्ञातव्यं नास्ति इति उच्यते। एतत् सर्वं कस्य सङ्गच्छते जीवात्मनः सङ्गच्छते न तु परमात्मनः इत्येवम् अत्र जीवात्मा एव उपदिष्टः। तस्यैव द्रष्टव्यत्वं श्रोतव्यत्वं सर्वम् उपदिश्यते इति अभिप्रायः पूर्वपक्षिणः। तस्मात् आत्मविज्ञानेन सर्वविज्ञानवचनं तत्कथं सङ्गमनीयम् उपसंहारः विरुध्येत किल पूर्वपक्षिणः इति चेत् तद्वचनं भोक्तृर्थत्वात् भोग्यजातस्य औपचारिकं द्रष्टव्यं तावदेव। औपचारिक गौणार्थो वक्तव्यः। कथं गौणार्थः भोक्तृर्थत्वात् भोग्यजातस्य इदं सर्वं भोग्यजातं भोक्तृर्थम् इति कृत्वा भोक्ता प्रधानः इत्यभिप्रायः। एवञ्च भोक्तरि ज्ञाते सर्वमिदं विदितं भवति इति अत्र यथा माध्वमतस्थाः एकविज्ञानेन सर्वविज्ञानप्रतिज्ञाम् इत्थमेव योजयन्ति इदानीमपि तथैव। इत्युक्ते एकविज्ञानेन सर्वविज्ञानं भवति इति न परन्तु एकस्मिन् विज्ञाते सर्वम् अनन्तरं ज्ञातव्यं नास्ति इत्यर्थः। मोक्षाय परमात्मा एव ज्ञातव्यः अन्यत् सर्वं ज्ञातव्यं नास्ति। अन्यत् सर्वम् अस्ति ज्ञातुं शक्यते इति न अस्ति परमार्थसत्यमेव वर्तते समग्रं जगत् तत् न ज्ञातव्यमस्ति। प्रधाने ज्ञाते सर्वं ज्ञातम् इति लोके यथा व्यवहारः। इदं पूर्वमपि मया उक्तं ग्रामः मया सम्यक् पूर्णतया दृष्टः इत्युच्यते। प्रधानाः ये पदार्थाः दृष्टाः तर्हि ग्रामो दृष्टः नगरं दृष्टम् इत्येवं लोके व्यवहारः। अयं गौणव्यवहार एव। सर्वा नगरी मया दृष्टा इति उच्यते। तत्र यत् प्रधानं द्रष्टव्यमस्ति तद् दृष्टं चेत् तथा लोके गौणव्यवहारो भवति। तद्वत् जीवात्मा प्रधानः। कथं प्रधानम् इत्युक्ते भोक्तृर्थत्वात् भोग्यजातस्य भोग्यजातं भोक्तृर्थमिति कृत्वा भोक्तुः प्राधान्यात् तस्मिन् दृष्टे स एव द्रष्टव्यः। शरीरातिरिक्तत्वेन सः अवगन्तव्यः एतावन्मात्रं तत्र प्रकरणस्य तात्पर्यम् इति पूर्वपक्षी आनयति। शरीरादिकार्यकरणसङ्घातेभ्यः अतिरिक्तः भोक्ता यः वर्तते जीवात्मा सः शरीरात् अतिरिक्तत्वेन ज्ञातव्यः सम्यगेव तावदेव। एतदपेक्षया अत्र किमपि नास्ति इति पूर्वपक्षिणाम् आशयः। एवं प्राप्ते ब्रूमः परमात्मोपदेश एवायं कस्मात् वाक्यान्वयात् इत्युक्ते तत्र समन्वयात् इति समन्वयसूत्रं। समन्वयात् सम्यगन्वयः समन्वयः सम्यक्त्वं तात्पर्यवत्वं तात्पर्येण अन्वयः यथा कथञ्चित् अन्वयो न। तात्पर्यलिङ्गैः यादृशं तात्पर्यं प्रतीयते तादृशतात्पर्यानुसारेण अन्वये क्रियमाणे
अस्माभिः उच्यमानम् आत्मतत्त्वमेव प्रतीयते इति उच्यते खलु। तत्र उपनिषत्सु सर्वासु उपनिषत्सु इदमेव आत्मतत्त्वं प्रतीयते इति यथा समन्वयाधिकरणे उक्तं तद्वदेव वाक्यान्वयात् वाक्यानां तात्पर्यलिङ्गैः गृह्यमाणम् अर्थम् आदाय यदा योजनं क्रियते तर्हि परमात्मा एव अत्र प्रतीयते इति अवगच्छामः। वाक्यं हि इदं पौर्वापर्येण अवेक्ष्यमाणं परमात्मानं प्रति अन्वितावयवं लक्ष्यते। वाक्यं हि इदम् इत्युक्ते प्रकरणम् इत्यर्थः। प्रकरणं हि इदम् इति वक्तव्यं। प्रकरणं हि इदं पौर्वापर्येण अवेक्ष्यमाणं पूर्वापरवाक्यसन्दर्भेण योजयित्वा परीक्ष्यते चेत् परमात्मानं प्रति अन्वितावयवं लक्ष्यते। प्रकरणस्य अवयवाः भवन्ति वाक्यानि, तत्तद्वाक्यानि, तेषां सर्वेषाम् एकवाक्यता लभ्यते इत्यर्थः। कथमिति तदुपपाद्यते। अमृतत्वस्य तु नाशास्ति वित्तेन इति याज्ञवल्क्यादुपश्रुत्य इदानीं क्रमेण प्रकरणं विचार्यते। तत्र प्रियसंसूचितेन आत्मना उपक्रमात् इति भवता पूर्वपक्षिणा उक्तं, तथा नास्ति इति। यतोहि उपक्रमस्तु ततोपि प्रागस्ति। यतोहि उपदेशस्य उपक्रमस्तु यद्यपि तत्रैव। याज्ञवल्क्यः न वा अरे पत्युः कामाय इत्येव उपदेशारम्भं करोति, परन्तु स च उपदेशोपक्रमः यदा सन्दिग्धो भवति, एवं खलु उपक्रमः तत्र उपक्रम इत्यनेन किं ग्राह्यम् इत्यत्र किञ्चित् विचारः अस्ति। सिद्ध्यादिषु वर्तते अयमेव उपक्रमो वा सः उपक्रमो वा, आख्यायिकाः यः उपक्रमः उपक्रमत्वेन स्वीकर्तव्यो वा, उपदेशस्य उपक्रमः उपक्रमत्वेन स्वीकर्तव्यो वा इत्यादि विचार्यमाणे उपदेशस्य उपक्रम एव उपक्रमत्वेन स्वीकर्तव्यः इति कश्चन निर्णयश्च कृतो वर्तते। पश्यन्तु, उपदेशोपक्रमः यत्र तत्रैव उपक्रमः शास्त्रोपक्रमः इति उक्तं वर्तते। अत एव गीतायाम् अशोच्यान् अन्वशोचस्त्वम् इति उपक्रमः गीताशास्त्रस्य उपक्रमः इति वदन्ति। धर्मक्षेत्रे कुरुक्षेत्रे इति न, यतः सः उपदेशो न, सः आख्यायिकायाः उपक्रमः। भगवतः उपदेशः कुत्र आरभ्यते? अशोच्यान् अन्वशोचस्त्वम् इत्यत्र आरभ्यते, सर्वधर्मान् परित्यज्य इत्यत्र समाप्यते। तर्हि इमौ उपक्रम उपसंहारौ इति निर्णीतम्। एवञ्च अत्र उपक्रमः तर्हि कः? तद्रीत्या पश्यामश्चेत् कः उपक्रमः इति चेत् पूर्वपक्षिणा उक्तरीत्या न वा अरे पत्युः कामाय पतिः प्रियो भवति इत्येव उपक्रमः। इदानीं परन्तु उपक्रम उपसंहाराभ्यां विरोधे आशङ्क्यमाने उपसंहारेण सह स्फुटो विरोधः यदा प्रतीयते तर्हि किं कर्तव्यं? तत्र उपक्रमोपसंहारयोः परस्परविरोधे उपक्रमप्राबल्यात् असञ्जातविरोधित्वन्यायेन उपक्रमानुसारेण स्वीकर्तव्यम् इत्येव पूर्वमीमांसकैरुपदिष्टमस्ति इति पूर्वपक्षिणा उक्तं। तदनुसारेण भोक्ता एव आत्मा अत्र प्रतिपाद्यते, उपसंहारस्तु अन्यथा नयः इत्युक्तं। परन्तु इदानीं तथा न वक्तव्यम् इति। यतोहि उपक्रमानुसारेण निर्णयो नाम अयम् उपक्रमन्यायः इत्युच्यते खलु। वेदो वा प्रायदर्शनादित्यत्र उक्तः न्यायः सः चरमपठितस्य किञ्चित् नियामकान्तरं तत्तात्पर्यकत्वे किञ्चित् नियामकान्तरं नास्ति चेत् उपक्रमन्यायः सञ्चरति। आम्, तदेव तत्र निर्णीततात्पर्यकः उपक्रमः उपसंहारापेक्षया बलीयान् इत्येव। निर्णीततात्पर्यकः उपक्रमः। इदानीं तत्र किं भवति? मया एवं चिन्तितमाचार्य, उपसंहारे यत् पठितं तस्य निर्णायिका युक्तिः नास्ति चेत् उपक्रमस्थः बलीयान् भवति। सत्यम्। एतत् सर्वं संक्षिप्य एकेन शब्देन उच्यते चेत् किं भवति? अन्यत् किमपि नियामकं यदि नास्ति तदा एव उपक्रमानुसारेण निर्णयः कर्तव्यः इति, तावदेव।
किमपि अन्यत् नियामकं यदि नास्ति, किमपि अन्यत् नियामकमस्ति चेत् नाम इदानीं उपसंहारस्य नियामकभावः एव उपक्रमस्य नियामकः इति आम् तथा आगतम् इदानीम् आगतम् उपसंहारः यदि अयम् उपक्रमः पश्यन्तु, अयम् उपक्रमः अन्यथा सिद्धः इत्युक्ते भवदुक्तार्थे भवदुक्तार्थमादायैव अयम् उपक्रमः नेतुं शक्यते इति स्थितिरत्र अस्ति वा इति परीक्षणीयम्। उपक्रमः स एव भवतु, उपदेशस्य उपक्रम एव उपक्रमः न इति न वदामः, परन्तु सः उपक्रमस्तु भवदुक्ताभिप्रायेणैव नेयः इति नास्ति। भवदुक्ताभिप्रायेण नाम भोक्तुः आत्मनः एव इह उपदेष्टव्यत्वं, द्रष्टव्यत्वं, श्रोतव्यत्वं, मन्तव्यत्वम् इति यदि न स्यात् तर्हि उपसंहारेण सह विरोधो भवति इत्येव खलु उक्तं। तथा न, अयञ्च विरोधः प्रकारान्तरेण परिहर्तुं शक्यते अस्माभिः। कथम् इत्युक्ते जीवब्रह्म ऐक्यवादिनः वयं, तर्हि जीवस्य स्वरूपेण उपक्रमं कृत्वा असंसार्य आत्मतत्त्वमादाय उपसंहारः इति तु अस्माकं न अपरिचितं, किन्तु बहुत्र इदं वर्तते। जीवस्वरूपम् अनूद्य तत्र प्रमिताधिकरणम् इति एकम् अधिकरणम् आसीत्, तस्य अन्ते लिखितं वर्तते द्वेधा हि वेदान्तानां प्रसिद्धिः प्रवृत्तिः, क्वचित् तु जीवातिरिक्तं परमात्मानं प्रदर्शयति, कुत्रचित् जीवस्वरूपम् अनूद्य तस्यैव परमात्मत्वं प्रतिपादयति इत्यस्ति प्रमिताधिकरणे भाष्यं। तद्वत् अत्र जीवस्वरूपं जैवेन रूपेणैव अनूद्य तस्य परमात्माभेदप्रतिपादने अयं सन्दर्भः यदि व्याख्यातुं शक्यते तर्हि कोऽपि विरोधो नास्ति। एवञ्च अयं परिहर्तुं शक्यः विरोधः इति स्थिते विनिगमकञ्च वर्तते इति स्थिते केवलम् उपक्रमानुसारेण अत्र उपक्रमे यद्दृष्टं तथैव निर्णयः इति तु नास्ति। तथा च पूर्वमीमांसकैः उक्तः यः उपक्रमन्यायः सः बहुभिरन्यैः न्यायैः बाध्यः वर्तते, सः बहुभिः अन्यैः न्यायैः बाध्यः इति ज्ञातव्यं। तस्मात् अतएव मया संक्षेपेण उक्तं किमपि अन्यत् विनिगमकं नास्ति, निर्णायकं नास्ति चेत् उपक्रमोक्तस्य ग्रहणम् इत्येव। अत्र तु नियामकान्तरमस्ति, यतोहि आख्यायिकायाः उपक्रमे कथं वर्तते इति यतोहि उपदेशारम्भे विद्यमानम् उपदेशोपक्रमः यः वर्तते सः इदानीं सन्दिग्धतात्पर्यको जातः। उपसंहारस्य उपक्रमानुसारेण नयनं कर्तव्यम् इति तु सम्यक्, परन्तु तद् नयनं कथं कर्तव्यम् इति तु न ज्ञायते खलु। यतोहि पूर्वपक्षिणा उक्तरीत्या औपचारिकम् अर्थमादाय नेयं वा अथवा जीवब्रह्म ऐक्याभिप्रायेण नेयं वा इति द्वेधा नयने सम्भाविते इदानीं उपक्रमानुसारेण भोक्ता एव आत्मा अत्र प्रतिपाद्यते इति वक्तुं न शक्यते। अतः तस्यापि उपक्रमः, आख्यायिकायाः उपक्रमः अत्र तात्पर्यग्राहको भवति वा इति परीक्षणीयं। तदानीं तद्भवति इति ज्ञायते। कथमिति तदुपपाद्यते अमृतत्वस्य तु नाशास्ति वित्तेन इति याज्ञवल्क्यादुपश्रुत्य। अमृतत्वस्य वित्तेन वित्तसाध्येन कर्मणा प्राप्तिर्न भवति, आशा नास्ति, नाम अमृतत्वविषयक अमृतत्वं सिद्ध्यति वा न वा इति आशापि नास्ति, प्रतीक्षापि नास्ति, वित्तसाध्येन कर्मणा इत्येवम् अमृतत्वस्य तु न आशास्ति वित्तेन इति याज्ञवल्क्यादुपश्रुत्य येनाहं नामृता स्यां किमहं तेन कुर्यां यदेव भगवान् वेद तदेव मे ब्रूहि इति अमृतत्वम् आशासानायाः मैत्रेय्याः, अमृतत्वम् आशासानायाः, अमृतत्वम् इच्छन्त्याः मैत्रेय्याः याज्ञवल्क्यः आत्मविज्ञानम् उपदिशति। अमृतत्वस्य कारणीभूतम् आत्मविज्ञानं याज्ञवल्क्यः उपदिशति। न च अन्यत्र परमात्मविज्ञानात् अमृतत्वमस्ति इति श्रुतिस्मृतिवादा वदन्ति। परमात्मविज्ञानात् अन्यत्र, अन्यत्र नाम अन्यत् इत्यर्थः, परमात्मविज्ञानात् अन्यत् अमृतत्वम् अन्यस्मात् इत्यर्थः, अन्यत् इति न, परमात्मविज्ञानात् अन्यस्मात् कारणात् अमृतत्वमस्ति इति कुत्रापि श्रुतिस्मृतिवादाः नाङ्गीकुर्वन्ति। परमात्मविज्ञानेनैव अमृतत्वं, तथा च आत्मविज्ञानेन सर्वविज्ञानम् उच्यमानं
न अन्यत्र परमकारणविज्ञानात् मुख्यम् अवकल्पते। एकविज्ञानेन सर्वविज्ञानम् इति उपपादनीयं तर्हि परमात्मविज्ञानमेव वक्तव्यं। न च एतद् औपचारिकमाश्रयितुं शक्यं। यत्कारणम् आत्मविज्ञानेन सर्वविज्ञानं प्रतिज्ञाय अनन्तरेण ग्रन्थेन तदेव उपपादयति। पश्यन्तु, इदमपि अस्ति। न केवलम् आत्मविज्ञानम् अस्मिन् श्रुते मते विज्ञाते सर्वं विदितं भवति इति प्रतिज्ञामात्रं कृतमिति न, तस्याः प्रतिज्ञायाः उपपादनञ्च तत्रैव उपनिषदि वर्तते। अग्रिमं वाक्यम्, अग्रिमवाक्यं न एकं वाक्यं न, बहूनि वाक्यानि। ह्यः मया तानि वाक्यानि न पठितानि। अस्माभिः ह्यः यत्र पठित्वा परिसमापितं ततः परम् इदं वाक्यं वर्तते। ब्रह्म तं परादात् योऽन्यत्र आत्मनो ब्रह्मवेद, क्षत्रं तं परादात् योऽन्यत्र क्षत्रात् आत्मनो योऽन्यत्र आत्मनो क्षत्रं वेद इत्यादि वाक्यानि वर्तन्ते। सर्वं तं परादात् योऽन्यत्र आत्मनः सर्वं वेद। कः अर्थः इत्युक्ते, यो हि ब्रह्मक्षत्रादिकं जगदात्मनः अन्यत्र स्वातन्त्र्येण लब्धसत्ताकं सद्भावं पश्यति तं मिथ्यादर्शिनं तदेव मिथ्यादृष्टं ब्रह्मक्षत्रादिकं जगत् पराकरोति भेददृष्टिमपोद्य इति। पश्यन्तु, ब्रह्म तं परादात्, परादात् इत्यस्य निराकुर्यात् इत्यर्थः। अत्र ब्रह्मशब्देन ब्राह्मणजातिः इत्यर्थः ग्राह्यः क्षत्रादिशब्दसमभिव्याहारात्। ब्राह्मणजातिः क्षत्रियजातिः इत्युक्ते सर्वे जीवाः वक्तव्याः भवन्ति, उपलक्षणविधया केषाञ्चित् ग्रहणं क्रियते इत्येवं समग्रस्य जगतः ग्रहणं कृतं तत्र। अत्र यथा न वा अरे पत्युः कामाय इति तु समग्रस्य जगतः ग्रहणमेव, तद्वदेव एतद् उत्तरवाक्यसन्दर्भेपि समग्रं जगद्गृहीतं, ब्रह्म क्षत्रम् इत्यादि। तत्र अयं वाक्यार्थः, ब्रह्मक्षत्रादिकं जगत् कीदृशं वर्तते इति चेत् आत्मन्येव अध्यस्तं वर्तते इति शास्त्रार्थः। समग्रं जगत् आत्मन्यध्यस्तम्। इदं तु वास्तविकं ज्ञानम्। इदं सर्वं सत्यमेव, परमार्थसत्यमेव इति तु भ्रमः। एवं स्थिते यः पुरुषः ब्रह्मक्षत्रादिकं जगत् आत्मनः अन्यत्र स्वातन्त्र्येण लब्धसद्भावं पश्यति इत्युक्ते परमार्थसत्यम् इति मन्यते, तं मिथ्यादर्शिनं तदेव मिथ्यादृष्टं ब्रह्मक्षत्रादिकं जगत् पराकरोति। तेन परमार्थसत्यत्वेन दृष्टः यः पदार्थः वर्तते स एव पदार्थः तं निराकरोति इत्येवं काल्पनिकभाषया उच्यते। इदं काल्पनिकभाषया उच्यते इत्युक्ते, कश्चित् जगति विद्यमानः पदार्थः मया यदि स्वातन्त्र्येण लब्धसत्ताकः इत्युक्ते परमार्थसत्यः इति यद्यहं गृह्णामि, तर्हि मम ग्रहणस्य विषयभूतः सः पदार्थ एव मां निगृह्णाति इत्यर्थः, मां निराकरोति। तस्यैव शापः मम भवति तस्य पदार्थस्यैव मम उपरि शापो भविष्यति इति श्रुतेः वाच्यार्थः। इत्युक्ते तात्पर्यं किं? भेदनिन्दायां तात्पर्यं, जगन्मिथ्यात्वपूर्वकं भेदनिन्दायां। भेददर्शिनं नाम परमार्थसत्यं किञ्चित् आत्मनो भिन्नं वर्तते इति यः पश्यति सः भेददर्शी। वयं न भेददर्शिनः। यत्किञ्चित् दृश्यते तत् परमार्थसत्यम् इति न मन्यामहे चेत् वयं न भेददर्शिनः। भिन्नं पश्यति इत्येतावन्मात्रेण भेददर्शित्वं नास्ति। भिन्नं परमार्थम् इति पश्यति तर्हि भेददर्शित्वं भवति। तथाविधाः ये भेददर्शिनः तेषां निन्दा सूचिता। भेददृष्टिम् अपोद्य निन्दां कृत्वा इदं सर्वं यदयमात्मा सर्वस्य वस्तुजातस्य ब्रह्मक्षत्रादिकं जगदेव पराकरोति इत्यस्य मया उक्तं खलु, ब्रह्मक्षत्रादिकं जगत् अनेन परमार्थ गृह्यमाणम् इति न, केवलं गृह्यमाणं न, परमार्थमिति गृह्यमाणम्। एवम् अन्यथा गृह्यमाणम्। अन्यथा गृह्यमाणं
ब्रह्मक्षत्रादिकमेव अस्मान् पराकरोति इति शापं करोति इति शपति इत्येव तत् वाच्यार्थः स एव तस्य विवक्षितार्थस्तु अन्यः तथा तथा एवं तत्र उच्यते खलु धर्मो रक्षति रक्षितः सोऽपि उपदेशः एवमेव मया रक्षितः धर्मः एव मां रक्षति इत्युक्ते धर्मस्तु न रक्षति वस्तुगत्या धर्मस्य नियामकः परमात्मा एव रक्षति रक्षणं दण्डनम् इत्यादिकं चेतनस्य धर्मः चेतनेनैव तत् कर्तुं शक्यते परन्तु एतद्द्वारा भवति इति कृत्वा औपचारिकप्रयोगः एव धर्म एव रक्षति इत्युक्ते रक्षणे अस्माकं श्रेयसे उपायो भवति इत्येव तात्पर्यं खलु तद्वदेव इदं जगदेव मां निन्दति यः अहं जगत् परमार्थसत्यमिति पश्यामि एवं रीत्या श्रुतिरस्ति अग्रे पश्यन्तु तदेव तर्हि भेददृष्टिम् अपोद्य इदं सर्वं यदयमात्मा इति सर्वस्य वस्तुजातस्य आत्म अव्यतिरेकम् अवतारयति इदं सर्वं यदयमात्मा इति तस्य उपसंहारश्च तर्हि स्पष्टं जातं पश्यन्तु भेददृष्टिं निन्दति उपसंहारं कथं करोति इदं सर्वं यदयम् आत्मा इदं सर्वं परिदृश्यमानं जगत् अयम् आत्मैव कः अभिप्रायः स्वातन्त्र्येण लब्धसत्ताकं नास्ति मिथ्या इति सर्वस्य वस्तुजातस्य आत्म व्यतिरेकम् अव्यतिरेकम् अवतारयति आत्मव्यतिरिक्तत्वं नास्ति इत्यवतारयति दुन्दुभ्यादिदृष्टान्तैश्च तमेव अव्यतिरेकं दृढयति दुन्दुभ्यादिदृष्टान्ताः तत्र केचन प्रयुक्ताः दुन्दुभेर्हन्यमानस्य न बाह्यान् शब्दान् शक्नुयात् ग्रहणाय दुन्दुभेस्तु ग्रहणेन शब्दो गृहीतः इति एतादृशाः दृष्टान्ताः तत्र वर्तन्ते तत्र दुन्दुभिशब्दः इत्यनेन शब्दसामान्यं तत्र दृष्टान्तस्य आशयः सामान्ये गृहीते तत्तादात्म्यापन्नाः विशेषाः अपि गृहीताः भवन्ति यथा एकेन मृत्पिण्डेन सर्वं मृन्मयं विज्ञातं स्यात् वाचारम्भणम् इति उच्यते खलु स एव तस्मिन्नेव आशये एते दृष्टान्ताः योजनीयाः सामान्ये गृहीते तत्तादात्म्येन विशेषाः अपि गृहीताः भवन्ति इत्येते सर्वे दृष्टान्ताः कस्य सङ्गच्छते इत्युक्ते एकविज्ञानेन सर्वविज्ञानप्रतिज्ञां वास्तविकीं मन्यमानस्य सङ्गच्छते न तु अन्यस्य इति ज्ञातव्यम् अस्य महतो भूतस्य निश्वसितमेतद् यदृग्वेदः इत्यादिना च प्रकृतस्य आत्मनः नामरूप कर्म प्रपञ्चकारणतां व्याचक्षाणः परमात्मानमेनं गमयति अत्रापि समग्रप्रपञ्चस्य कारणत्वं तत्तादात्म्यं विना न घटते तच्च तादात्म्यं परमात्मनः सम्भवति सर्वव्यापी मायाद्वारा सर्वव्यापकः जगत् परिणामी उपाधिः परिणामी कारणं तस्यैव खलु उपाधिः इति कृत्वा तद्वारा तस्य सर्वात्मकत्वं वर्णयितुं शक्यं न तु जीवस्य जीवस्य उपाधिः अविद्या सा च अपरिच्छिन्ना इति पक्षेपि सा अविद्या जगत्कारणं नास्ति खलु समग्रजगत्कारणमिति नोच्यते जगदाकारेण परिणममानमिति नोच्यते तत्र वाचस्पतिमिश्रमतेपि समग्रजगत् स्वस्य स्वाविद्यायाः परिणामो न भवति स्वकीयं जगदेव तत्रापि परिणामिकारणता नापेक्ष्यते इत्यपि वाचस्पतिमिश्रमतं वर्ण्यते यतः अविद्या तु द्वारकारणमात्रं निमित्तमात्रम् इति तेषां पक्षः वर्तते इति तस्मात् कस्यापि मते जीवोपाधिः समग्रजगदाकारेण परिणममाना न भवति अन्ततो गत्वा दृष्टिसृष्टिवादे किं भवति स्वेन यद् दृश्यते तदेव खलु स्वाविद्यापरिणामः तस्मात् समग्रजगदाकारेण परिणममानः कश्चन उपाधिरस्ति वा इत्युक्ते अस्ति परमात्मन एव न अन्यस्य इत्येव इति अवगन्तव्यं तथा च परमात्मानमेव गमयति प्रक्रियां पश्यामश्चेदपि एतादृश उक्तयः परमात्मानं गमयति जगत्कारणीभूतं परमात्मानमेव गमयति इत्येव वक्तव्यं तादृशजगत्कारणीभूतस्य परमात्मनः
उपसंहारकरणं परमात्मानम् उक्त्वा उपसंहारकरणं किं गमयति इत्युक्ते शुद्धयोरैक्यं गमयति इति पश्चादस्माभिर्वक्तव्यम्। शुद्धचिन्मात्रस्य ऐक्यम् आदाय उपक्रमोपसंहारयोर्विरोधपरिहर्तव्यः इति। एवञ्च उपक्रमोपसंहारयोर्विरोधे परिह्रियमाणे जीवब्रह्म ऐक्यं लभ्यते इति ज्ञातव्यं। तथा विवक्षा वर्तते। तथैव एकायनप्रक्रियायाम् अपि सविषयस्य सेन्द्रियस्य सान्तःकरणस्य प्रपञ्चस्य एकायनम् अनन्तरमबाह्यं कृत्स्नं प्रज्ञानघनं व्याचक्षाणः परमात्मानमेनं गमयति। अत्र एकायनप्रक्रिया इत्युक्ते प्रलयनिरूपणसन्दर्भः कश्चन वर्तते बृहदारण्यके। तत्रैव अग्रे दूरेन एकायनप्रक्रिया इति उच्यते। एकस्मिन् विलयः इति। एकायनप्रक्रियायामपि सविषयस्य सेन्द्रियस्य सान्तःकरणस्य प्रपञ्चस्य एकायनम् एकभूतं प्रलयस्थानम् एकभूतं विलयस्थानम् इत्युक्त्वा अनन्तरम् अबाह्यम् कृत्स्नं प्रज्ञानघनम् इति इत्येवं शब्दैः तस्य स्वरूपं निर्वर्ण्यते। इत्येवं व्याचक्षाणः परमात्मानम् एनं गमयति। तस्मात् परमात्मन एवायं दर्शनाद्युपदेश इति गम्यते। परमात्मा एव अत्र प्रलयाद्याधारः। सर्वजगत् स्वोपाधिना सर्वजगत्तादात्म्यापन्नः परमात्मा एव अत्र उपसंहारे प्रतीयते इति गम्यते। एतावत् जातं। यत्पुनरुक्तं प्रियसंसूचित उपक्रमात् विज्ञानात्मन एवायं दर्शनाद्युपदेश इति। उपक्रमविरोधः कथं परिहर्तव्यः इति इतः परं चिन्ता। तत्र त्रेधा मतभेदः उक्तः। मतभेदो नाम पूर्वपक्ष एव। अन्तिमं मतमेव सिद्धान्तः। अवस्थितेरिति काशकृत्स्नः इति सिद्धान्तः। प्रतिज्ञासिद्धेर्लिङ्गम् आश्मरथ्यः इति आश्मरथ्यस्य मतम्। उत्क्रमिष्यतः एवं भावादित्यौडुलोमिः इति औडुलोमि मतम्। एतद्वयं सिद्धान्तसम्मतं न। अन्येषां केषाञ्चित् मतं पूर्वपक्षत्वेन उपस्थाप्य तृतीयं पक्षं स्वपक्षत्वेन भाष्यकारः न सूत्रकारः उपस्थापयति। तत्र कथं मतभेदः इति सूक्ष्मः मतभेदः, अत्यन्तं सूक्ष्मः, सः अवगन्तव्यः। नाम उपक्रम उपसंहारयोर्विरोधपरिहाराय त्रेधा रीतिः समाश्रियते। यत्पुनरुक्तं प्रियसंसूचित उपक्रमात् विज्ञानात्मन एवायं दर्शनाद्युपदेश इति अत्र ब्रूमः। प्रतिज्ञासिद्धेर्लिङ्गमाश्मरथ्यः इति। अस्तु प्रतिज्ञा आत्मनि विज्ञाते सर्वमिदं विज्ञातं भवति, इदं सर्वं यदयमात्मा इति च। तस्याः प्रतिज्ञायाः सिद्धिं सूचयत्येतल्लिङ्गं यत् प्रियसंसूचितस्य आत्मनः द्रष्टव्यत्वादिसङ्कीर्तनं। यदि हि विज्ञानात्मा परमात्मनः अन्यः स्यात् ततः परमात्मविज्ञानेऽपि विज्ञानात्मा न विज्ञातः इत्येवम् इत्येकविज्ञानेन सर्वविज्ञानं यत् प्रतिज्ञातं तद् हीयेत। तस्मात् प्रतिज्ञासिद्ध्यर्थं विज्ञानात्मपरमात्मनोर् अभेदांशेन उपक्रमणम् इत्याश्मरथ्यः आचार्यो मन्यते। प्रायेण किमुक्तम् इति स्पष्टं, परन्तु अत्र कः मतभेदः इति तु अस्माकं स्पष्टं न भवति। अत एव मया सूक्ष्मः इत्युक्तम्। अत्र पश्यन्तु, आश्मरथ्येन आचार्येण किम् असङ्गतं किमपि उक्तं वा? नोक्तं खलु इति प्रतिभाति। सम्यगेव तैः उक्तं। पुनः पठामि। प्रतिज्ञासिद्धेर्लिङ्गम् इत्युक्ते प्रतिज्ञोपपत्त्यर्थं। प्रतिज्ञा नाम एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा। अस्त्यत्र प्रतिज्ञा आत्मनि विज्ञाते सर्वमिदं विज्ञातं भवति, इदं सर्वं यदयमात्मा इति च। सर्वतादात्म्यम् एतदनुसारेण वक्तव्यम्। तस्याः प्रतिज्ञायाः सिद्धिं सूचयति एतल्लिङ्गम् इति। एतल्लिङ्गं नाम किं? भोक्तुः आत्मना उपक्रमः। भोक्तारमादाय अस्य प्रकरणस्य उपक्रमो जातः खलु। एवं विधः यः उपक्रमः सः किं सूचयति इति चेत्
इमां प्रतिज्ञां सूचयति अन्ते वक्ष्यमाणां प्रतिज्ञां सूचयति कथं सूचयति इति वदति तस्याः प्रतिज्ञायाः सिद्धिं सूचयत्येतल्लिङ्गं यत् प्रियसंसूचितस्यात्मनः द्रष्टव्यत्वादिकीर्तनं प्रियसंसूचितः आत्मा द्रष्टव्यः भोक्त्रात्मा द्रष्टव्यः इति यदुच्यते तत् प्रतिज्ञामेव एकविज्ञानेन सर्वविज्ञानप्रतिज्ञामेव सूचयति कथम् इत्युक्ते यदि हि विज्ञानात्मा परमात्मनः अन्यः स्यात् ततः परमात्मविज्ञानेपि विज्ञानात्मा न विज्ञातः एवं खलु यदि अन्यः स्यात् तर्हि परमात्मा ज्ञातः इत्युक्ते परमात्मा एव ज्ञातः विज्ञानात्मा तु ततः अन्यः स तु न ज्ञातः स्यात् इत्येवं ततः परमात्मविज्ञानेपि विज्ञानात्मा न विज्ञातः इत्येकविज्ञानेन सर्वविज्ञानं यत् प्रतिज्ञातं तद् हीयेत इयं प्रतिज्ञा उपपादयितुं न शक्येत तस्मात् प्रतिज्ञा उपपादनीया खलु तदर्थं किं वक्तव्यं विज्ञानात्मपरमात्मनोः ऐक्यं वक्तव्यम् एवञ्च ऐक्यमादाय इव जीवात्मपरमात्मनोः ऐक्यमादाय इव उपक्रमोपसंहारयोर्विरोधः परिहर्तव्यः इत्येव उक्तम् आश्मरथ्येन आचार्येण तदस्माकं सिद्धान्त एव खलु स एव खलु सिद्धान्तः कर्तव्यः तर्हि इदं मतान्तरम् इति कथमुच्यते इत्युक्ते तत्र व्याख्यानतो विशेषप्रतिपत्तिः इति वैयाकरणाः वदन्ति खलु तद्वत् व्याख्यानात् तस्य मतवैलक्षण्यं ज्ञातुं शक्यते भाष्यकारैरपि न सूचितमिति न भाष्यकारैः सूच्यते कथं सूच्यते पश्यन्तु तस्मात् प्रतिज्ञासिद्ध्यर्थं विज्ञानात्मपरमात्मनोरभेदांशेन उपक्रमणम् इत्याश्मरथ्यः आचार्यो मन्यते अभेदांशेन इत्युक्तं खलु तत्रैव सिद्धान्तिना सह विरोधः अभेदांशेन इति तथा हि अत्र आश्मरस्थ्यस्य मतं किमिति आदौ अवगन्तव्यं जीवब्रह्मणोः सर्वदा भेदोप्यस्ति अभेदोप्यस्ति भेदोपि सत्यः अभेदोपि सत्यः इति मतवादी अयं जीवब्रह्मणोः सार्वधिकभेदाभेदवादी तर्हि किञ्चिदवच्छेदेन भेदः किञ्चिदवच्छेदेन अभेदः इति विरोधः परिहर्तव्यश्च भेदश्च वर्तते अभेदश्च वर्तते इत्युक्ते तव मतं तत्रैव विरुद्धं किल इत्युक्ते तथा न अवच्छेदकभेदेन भेदाभेदयोः उपपादनं कर्तव्यं तथा च भेदाभेदयोः उभयोरपि उपपादनं सम्भवः इति इत्येवम् आश्मरथ्यस्य मतम् यथा कारणकार्ययोः तादात्म्यं तथा तत् तादृशमेव भवति इदमपि वदन्ति तत्र वृक्षस्य तत्रापि अवच्छेदकभेदेनैव भेदाभेदः तथैव तत्रैव तद्वेधा उपपादयन्ति तदपि ज्ञातव्यं तत् तादात्म्यस्थले सर्वत्र भिन्नावच्छेदेन इति न अस्माभिरुच्यमानं तत् इदानीं मया मध्ये वक्तुम् आरभ्यते चेत् अन्यत्र गच्छति तत्र उपादानोपादेयोस्तादात्म्यमिति उच्यते खलु तद्विषये ब्रह्मानन्दीयादिषु कश्चित् निष्कर्षः कृतः एवं तत् अनन्तरं वदामि इदानीं यतोहि भेदाभेदयोः सामानाधिकरण्यं वक्तुं न शक्यते भेदाभेदयोः सामानाधिकरण्यं वक्तुं पश्यामः तत्र विरोधपरिहारस्तु नैयायिकैः क्रियमाणः विरोधपरिहारः अन्यः मीमांसकवेदान्तिनोः अन्यः सम्प्रदायः तत्रापि मीमांसकानां वेदान्तिनां च अवान्तरभेदः सर्वं तत्र सनिष्कर्षः पठनीयः विषयः इदानीं तत्र न प्रविशामि ब्रह्मानन्दीये अस्ति तत्र तदा पश्यामः अत्र किमुच्यते अवच्छेदकभेदेन विरोधं परिहृत्य इत्येव एतेपि वदन्ति वृक्षस्य शाखाभ्यः भेदः अस्ति अभेदोप्यस्ति इति उच्यते वृक्षस्य शाखाभ्यः शाखात्वेन रूपेण भेदः वृक्षत्वेन रूपेण अभेदः इति शाखायां वृक्षत्वमपि अस्ति शाखात्वं च अस्ति तत्र शाखात्वेन भेदः शाखा इति उच्यमानं भिन्नं शाखायां वृक्षत्वेन वृक्षत्वं रूपं धर्मं पुरस्कृत्य अभेदश्च इति उच्यते खलु लोके तदुभयमपि सम्यगेव इतिवत् किञ्चित् अवच्छेदकभेदमादाय जीवब्रह्मणोः सर्वदा भेदाभेदौ स्तः इति एतेषां मतम्
तत्र भेदमादाय लोकव्यवहारः भेदांशमादाय लोकव्यवहारः अभेदांशमादाय मोक्षः इति च। तथा च किं भवति अभेदांशमादाय इव एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा निर्वाहः। एवञ्च अयं विषयः एवमेव विरोधपरिहारः कर्तव्यः। भेदाभेदयोरुभयोरपि सत्यत्वं स्वीकृत्य तत्र भेदांशेनैव लोकव्यवहारः व्याख्येयः, अभेदांशेनैव मोक्षः, एकविज्ञाने सर्वविज्ञानम् एतत् सर्वम् उपपादनीयम् इत्येवम् उपनिषद्वाक्यानां योजनं कुर्वन् आचार्यः आश्मरथ्यः इति। तथा च इदानीम् अस्माकं मतं न इति अवगन्तुं शक्यते। यतोहि भेदस्यापि पारमार्थिकसत्यत्वम् अवच्छेदकभेदमादाय सः वक्तुम् इच्छति, काल्पनिकत्वं न वदति। अवच्छेदकभेदमादाय परिहारः इत्युक्ते पुनः काल्पनिकत्वं न वक्तव्यम् इत्येव। अतः अस्य मतं परमसिद्धान्तः इति न स्वीकृतम्। अनन्तरम् अग्रिमं मतम् उत्क्रमिष्यतः एवं भावादित्यौडुलोमिः इति। विज्ञानात्मन एव देहेन्द्रियमनोबुद्धिसङ्घातोपाधिसम्पर्कात् कलुषीभूतस्य ज्ञानध्यानादिसाधनानुष्ठानात् सम्प्रसन्नस्य देहादिसङ्घातात् उत्क्रमिष्यतः परमात्मैक्योपपत्तेः इदम् अभेदेन उपक्रमणम् इत्यौडुलोमिराचार्यो मन्यते। पश्यन्तु, अत्रापि किम् अत्र अस्माकं सम्मत एव अंशः, सम्मतमेव इदमपि इति भाति। किञ्चित् अन्यः अंशः उक्तः तावदेव, अत्र विरुद्धं किमपि नास्ति किल इत्येव भाति। विज्ञानात्मनः एव देहेन्द्रियमनोबुद्धिसङ्घातो उपाधिसम्पर्कात् कलुषीभूतस्य सांसारिकैर्धर्मैः कलुषीभूतस्य किं कर्तव्यं? ज्ञानध्यानादिसाधनानुष्ठानं कर्तव्यं। तेन अनुष्ठानेन सम्प्रसन्नस्य यदा सः शुद्धो भवति तदानीं देहादिसङ्घाताद् उत्क्रमणं तस्य भवति। मोक्षकाले तात्पर्यं, मोक्षकाले देहादिसङ्घाताद् उत्क्रमणं तस्य भवति। एवम् उत्क्रमिष्यतः परमात्मैक्यम् उपपद्यते। अस्य अर्थः कः इत्युक्ते आश्मरथ्यस्य मतापेक्षया अस्य मते किं वैलक्षण्यम् इति चेत् स्वल्पं वैलक्षण्यम् इति। इदमपि व्याख्यानादेव अवगन्तुं शक्यते। संसारे भेद एव मोक्षे अभेद एव इति वादी औडुलोमि। पूर्वं कथमासीत्? भेदः अभेदश्च सार्वधिकः इति आसीत् आश्मरथ्यस्य मतम्। औडुलोमि मतं तथा न। संसारे भेद एव, अभेदो नास्ति। संसारे विद्यमानं भेदं परित्यज्य मोक्षदशायां सः अभेदं प्राप्नोति इत्युक्ते संसारदशायाम् अविद्यमानः अभेदः मोक्षदशायाम् उत्पद्यते इति मतं। कस्य? औडुलोमिनः मतं, औडुलोमेः मतं। संसारे ज्ञायते खलु? एतदादाय सः वदति उत्क्रमिष्यतः एवं भावः इत्यस्य अर्थः कः? संसारदशायाम् एवं भावो नास्ति। एवं भावो नाम ऐक्यं, प्रकृते विवक्षितम् ऐक्यम्, आश्मरथ्येन उक्तम् ऐक्यं। तत् जीवात्मपरमात्मा ऐक्यं कदा भवति? उत्क्रमिष्यतः, मोक्षकाले संसारं परित्यज्य गच्छतः जीवस्य परमात्मैक्यं भवति, न तु संसारदशायाम्। एतदुपपादनायैव भोक्तुरात्मना उपक्रमः कृतः, भोक्तुरात्मनः उपक्रमः कृतः। मोक्षदशायाम् ऐक्यम् अत्यन्त ऐक्यं सम्भवति वा एतेषां मते? न भवति, मिश्रणरूपं भवति वा? न, अत्यन्त ऐक्यमेव उच्यते। अत्यन्त ऐक्यमेव उच्यते। मोक्षदशायाम् अत्यन्त ऐक्यं, संसारदशायाम् अत्यन्तभेदः। स च भेदः नश्यति, ऐक्यम् उत्पद्यते। पूर्वम् अविद्यमानम् ऐक्यं कथं मोक्षदशायाम् अत्यन्त ऐक्यं भवति? तन्न प्रष्टव्यं, तदिदानीं तस्य उत्तरं नास्ति। एवं सः वदति तावदेव। एतादृश अनुपपत्तयस्तु सन्ति एव। एवञ्च किं जातं? यदि एवं मतं स्वीकृतं तर्हि संसारदशायां विद्यमानः यः भेदः सोऽपि सत्यः,
मोक्षदशायां विद्यमानं यद् ऐक्यं तदपि सत्यम् इति जातं। पश्यन्तु, उपनिषद्वाक्यानां परस्परविरोधं परिहर्तुं बहवः मार्गाः प्राचीनैः अन्विष्टाः वर्तन्ते इति ज्ञायते अनेन। अस्माकं साम्प्रदायिकीं पद्धतिम् अनुसृत्य भगवत्पादैः यद् दर्शितं तत् यावत्पर्यन्तं न दर्शितं तावत्पर्यन्तं महान् क्लेशः अनुभूतः अस्ति बहुभिः। एतत् कथं योजनीयं, परस्परविरुद्धं खलु उच्यते इत्येतत् सर्वं जगन्मिथ्यात्ववादम् अनादाय योजयितुं प्रयत्नः कृतः अस्ति बहुभिः। तत् न शक्यते इति वक्तव्यं। तदर्थमेव एतावता भगवत्पादैरेव तत् नूतनतया उक्तमिति न, प्राचीनैरेव उक्तमस्ति। तम् अभिप्रायम् अनवगत्यापि अनेके उपनिषद्वाक्यानां योजनाय यत्नं कृतवन्तः सन्ति इति ज्ञायते। एवं तर्हि किं जातम् अत्र औडुलोमि मते किं वैलक्षण्यम् इत्युक्ते सः संसारदशायां भेदः मोक्षदशायां भेदः इति वदति, तावदेव। तद् वक्तव्यं खलु। इदं मतं सूचयितुमेव अत्र परमात्मकप्रकरणं जीवात्मना उपक्रम्यते इति। उपक्रमे जीवात्मा एव अस्ति, उपसंहारे परमात्मा एव अस्ति। कुतः इत्युक्ते अयम् उपक्रमे किमर्थं परामृष्टः जीवात्मा? यतः अयं यदा श्रवणमनन निधिध्यासनादि साधनानुष्ठानं समापयति, इत्युक्ते मोक्षस्य योग्यो भवति, तदानीं मोक्षं प्राप्तुं यदा सः योग्यो भवति तदानीम् ऐक्यं प्राप्नोति। परमात्मना सह ऐक्यमेव मोक्षः, तत्तु अङ्गीकृतमस्ति। तदेव भाग्यम्, ऐक्यम् अङ्गीकृतमिति। ऐक्यम् अनादाय कथञ्चिद्वा ऐक्यम् अनादाय उपनिषद्वाक्यानि योजयितुं न शक्यन्ते इति निर्णीतमस्ति। तत् कथं निरूपणीयम् इत्यत्र मार्गो न लब्धः बहूनामिति भाति। एवञ्च इदमेव विज्ञानात्मन एव देहेन्द्रियमनोबुद्धिसङ्घातोपाधिसम्पर्कात् कलुषीभूतस्य ज्ञानध्यानादिसाधनानुष्ठानात् सम्प्रसन्नस्य देहादिसङ्घातात् उत्क्रमिष्यतः परमात्मैक्योपपत्तेदिदम् अभेदोपक्रमणम् इत्यौडुलोमिराचार्यो मन्यते। श्रुतिश्च एवं भवति। एष सम्प्रसादः अस्मात् शरीरात् समुत्थाय परञ्ज्योतिरूपसम्पद्य स्वेन रूपेण अभिनिष्पद्यते इति इदं वाक्यं तस्य महावाक्यवत् औडुलोमि मतस्थानाम् इदं वाक्यम् अतीव मुख्यम्। यतः तत्र सम्प्रसादात् अस्मात् शरीरात् समुत्थाय परञ्ज्योतिरूपसम्पद्य स्वेन रूपेण अभिनिष्पद्यते इति तत्र ऐक्यं प्राप्नोति इत्यर्थः। एतावत्पर्यन्तम् ऐक्यं नासीत्, इतः परं प्राप्यते। तत्र तावन्मात्रम् इति। क्वचिच्च जीवाश्रयमपि नामरूपं नदीनिदर्शनेन ज्ञापयति। यथा नद्यस्यन्दमानाः समुद्रे अस्तं गच्छन्ति नामरूपे विहाय। अत्र किं कृतं? नामरूपे विहाय गच्छन्ति इत्युक्ते नामरूपे एतावत्पर्यन्तम् आस्तां ते परमार्थसत्ये एव इति। एतावत्पर्यन्तं संसारदशायां नामरूपे स्तः एव जीवस्य, तत्सर्वं सत्यमेव अस्ति। इदानीं किं भवति? यदा अयं तत्त्वज्ञानिन मोक्षं प्राप्नोति तदानीं यथा नद्यस्यन्दमानाः समुद्रे अस्तं गच्छन्ति नामरूपे विहाय, तथा विद्वान् नामरूपाद् विमुक्तः वास्तविकमेव नामरूपादिकं परित्यज्य परात् परं पुरुषमुपैति दिव्यम् ऐक्यं प्राप्नोति। ऐक्यं नाम परमं, तत्र परमं साम्यम् इति अग्रे वर्तते खलु, तेन अत्यन्त ऐक्यम् इति ज्ञायते इति च वर्णयन्ति। तदस्माकमपि सम्मतं, परन्तु किम् अत्र शोधनीयम्? अविद्यमानम् ऐक्यं प्राप्नोति इति न शक्यते। ऐक्यं तु पूर्वमेव अस्ति, भेदभ्रमेण सह तिरोहितः इति वक्तव्यं। तदा अद्वैतसिद्धान्त एव अस्माकम् आगतः। तद् अनादाय अन्यत् सर्वम् उक्तम् इति स्थितिः। यथा लोके नद्यः स्वाश्रयमेव नामरूपं विहाय समुद्रम् उपयन्ति, एवं जीवोऽपि स्वाश्रयमेव नामरूपं विहाय परं पुरुषमुपैति हि इति हि तत्र अर्थः प्रतीयते। एवं खलु अर्थः प्रतीयते इति दृष्टान्तदार्ष्टान्तिकयोस्तुल्यतायै अयमेव अर्थो वक्तव्यः इत्युक्त्वा
औडुलोमिः तत्र विरोधं परिहरति। अत्र समापयामि। अग्रे वास्तविकं मतं प्रदर्श्य अधिकरणम् उपसंहर्तव्यमस्ति। अवस्थितेरिति काशकृत्स्नः इति। श्वः पश्यामः। ओम्। तन्नो